स्वर्गापवर्गगममार्गविमार्गणेष्ट सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्यां दिव्यध्वनिर्भवति ते विशदार्थसर्व भाषा स्वभावपरिणामगुणैः प्रयोज्या। हे चरक, आपकी दिव्य ध्वनि सब जीवों को स्वर्ग और मोक्ष का मार्ग बताने में सक्षम है। समस्त प्राणियों को सत्य धर्म का रहस्य समझाने में कुशल है। गंभीर अर्थ वाली होकर भी अत्यंत स्पष्ट है और जगत के सभी आतुरों का, सभी जीवों का, सभी वैद्यों को अपनी बुद्धि के अनुरूप परिणत होने वाली है। यानी कि त्रिविध शिष्य जो है, मंद बुद्धि वाले हो चाहे तीक्ष्ण बुद्धि वाले हो, उन सभी को आपकी वाणी जो है उनके लैंग्वेज में आप की वाणी उनको समझ में आती है। तो आइए, ये हमारा परम सौभाग्य है कि आपकी वाणी का उच्चारण हमें हर दिन करने को मिल रहा है और उसके पीछे का निर्मल भाव जानते अजानते ही हमारे अंदर आसानी से प्रवेश करता चला जा रहा है, जिसकी वजह से हमें एक अलौकिक शांति का अनुभव हो रहा है। तो आइए, आज का पारायण यानी कि चरक शारीर स्थान अध्याय 5 से लेकर 8 तक हम देखेंगे। शुरुआत करते हैं आतुर रक्षा स्तोत्र से। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृताः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्नि रक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं। चक्षु सूर्य दिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव। रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा। वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो। एता देहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि। स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां। स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवासेन्द्रगाः। पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव। ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यथाः इति स्वाहा। एते वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। पंचमोऽध्यायः अथातः पुरुषविषयं शारीरं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः। पुरुषोऽयं लोकसंवितः इत्युवाच भगवान् पुनर्वसु आत्रेयः। यावन्तो हि लोके मूर्तिमन्तो भावविशेषास्तावन्तः पुरुषे यावन्तः पुरुषे तावन्तः लोके इति एवं वादेन भगवन्तम् आत्रेयम् अग्निवेश उवाच। न एतवता वाक्येन उक्तं वाक्यार्थम् अवगाहमहे भगवता बुद्ध्या भूयस्तरमतो अनुव्याख्यास्यामानं शुश्रूषामहम् इति। तम उवाच भगवान् आत्रेयः। अपरिसंख्येया लोकावयव विशेषाः पुरुषावयव विशेषा अप्यपरिसंख्येयाः तेषां यथा स्थूलं कतिचित् भावान् सामान्यम् अभिप्रेत्य उदाहरयिष्यामः तान् एकमना निबोध। सम्यक् उपवर्ण्य मानान् अग्निवेश। षड्धातवः समुदिताः पुरुष इति शब्दं लभन्ते तद् यथा पृथिव्यापस्तेजो वायोराकाशं ब्रह्म च अव्यक्तम् इति एत एव च षड्धातवः समुदिताः पुरुष इति शब्दं लभन्ते। तस्य पुरुषस्य पृथिवी मूर्तिः आपा क्लेदाः तेजो अभिसन्तापः वायु प्राणः वियत् सुशिराणि ब्रह्म अंतरात्मा। यथा खलु ब्राह्मी विभूतिर्लोके यथा तथा पुरुषेऽप्यान्तरात्मिकी विभूतिः। ब्रह्मणो विभूतिर्लोके प्रजापतिरन्तरात्मनो विभूतिः। पुरुषे सत्वं यस्तु इन्द्रोलोके स पुरुषे अहंकारः। आदित्यस्त्वादानं रुद्रो रोषः सोमो प्रसादः वसवः सुखम् अश्विनौ कान्तिः मरुदुत्साहः विश्वदेवो सर्वेन्द्रियाणि सर्वेन्द्रियार्थाश्च तमो मोहः ज्योतिर्ज्ञानं। यथा लोकस्य सर्गादिस्तथा पुरुषस्य
गर्भाधानम यथा कृतयुगम एवं बाल्यम यथा त्रेता तथा यौवनम यथा द्वापरस तथा स्थावीर्यम यथा कलिर एवं आतुर्यम यथा युगान्तस तथा मरणम इति। एवं एतेन अनुमानेन अनुक्तानाम् अपि लोकपुरुषयोर अवयवविशेषाणाम् अग्निवेश सामान्यं विद्यादिति। एवं वादिनं भगवन्तम् आत्रेयम् अग्निवेश उवाच। एवं एतत् सर्वम् अनपपादं यथोक्तं भगवता लोकपुरुषयोः सामान्यं किं न अस्य सामान्य उपदेशस्य प्रयोजनमिति। भगवान उवाच शृणु अग्निवेश सर्वलोकम् आत्मना आत्मानं च सर्वलोके समम् अनुपश्यतः सत्या बुद्धि समुत्पद्यते। सर्वलोकं हि आत्मनि पश्यतो भवत्यात्मवेव सुखदुःखयोः कर्ता न अन्य इति। कर्मात्मकत्वाच्च हेत्वादिभिर्युक्तः सर्वलोको अहम् इति विदित्वा ज्ञानं पूर्वम् उत्थापयते अपवर्गायेति। तत्र संयोगापेक्षी लोकशब्दाः षड्धातुसमुदायो हि सामान्यतः सर्वलोकः। तस्य हेतुः उत्पत्तिः वृद्धिः उपप्लवः वियोगश्च। तत्र हेतुरुत्पत्ति कारणम् उत्पत्तिर्जन्म वृद्धिराप्यायनम् उपप्लवो दुःखागमः षड्धातु विभागो वियोगः सजीवापगमः स प्राणनिरोधः स भङ्गः स लोकस्वभावः। तस्य मूलं सर्वोपप्लवानां च प्रवृत्तिः निवृत्तिरुपरमः प्रवृत्तिर्दुःखं निवृत्तिः सुखमिति यज्ञानाम् उत्पद्यते तत्सत्यं। तस्य हेतुः सर्वलोक सामान्य ज्ञानम् एतत् प्रयोजनं सामान्य उपदेशस्य इति। अथ अग्निवेश उवाच किं मूला भगवन् प्रवृत्तिः निवृत्तौ च क उपाय इति। भगवान् उवाच मोह इच्छा द्वेष कर्म मूला प्रवृत्तिः तज्जाहि अहंकार संग संशय अभिसंप्लवा अभ्यपात विप्रत्याय विशेष अनुपायास्तरुणम् इव द्रुममति विपुल शाखास्तरव विभूय पुरुषम अवत्य उत्तिष्ठन्ते यही अभिभूतो न सत्ताम अतिवर्तते। तत्र एवं वाजितर उपवित्त वृत्त बुद्धिशील विद्याभिजन वयो वीर्य प्रभाव संपन्नो अहम इति अहंकारः यत् मनोवाक्काय कर्म नापवर्गाय ससंगाः कर्मफल मोक्ष पुरुष प्रेत्याभावादयः सन्ति वा न इति संशयः सर्व अवस्था अस्वन्यो अहम स्रष्टा स्वभाव संसिद्धो अहमहं शरीरे इंद्रिय बुद्धि स्मृति विशेष पराश्रिति ग्रहणम अभिसंप्लवः मम मातृपितृ भ्रातृदार आपत्य बंधु मित्र भृत्य गणो गणस्य च अहम इत्य भवपातः कार्य हित आहितो शुभाशुभेषु विपरीताभिनिवेशो विप्रत्ययः ज्ञाज्ञयोः प्रकृति विकारयोः प्रवृत्ति निवृत्तयोश्च सामान्य दर्शनम अविशेषः प्रोक्षणानुषणानि अग्निहोत्र त्रिश्रवणाभ्युक्षणावहन याजन यजन याचन सलिल हुताशन प्रवेशादयः समारंभाः प्रोच्यन्ते हि अनुपायाः एवं अयम धी धृति स्मृतिर अहंकाराभिनिविष्टः सक्तः संशयो अभिसंप्लवद बुद्धिर अभ्यवपतितो अन्यथा दृष्टिर अविशेषग्राही विमार्ग गतिर निर्वास वृक्षः सत्व शरीर दोष मूलानां सर्व दुःखानां भवति। एवं अहंकारादिभिर्दोषैः भ्राम्यमानो न अतिवर्तते प्रवृत्तिं सा च मूलम् अघस्य। निवृत्तिर अपवर्गाः तत्परं प्रशान्तं तद अक्षरं तद्ग्रस मोक्षः तत् मुमुक्षूणाम् उदयानि व्याख्यास्यामः। तत्र लोकदोषदर्शिनो मुमुक्षोरादित एव आचार्य अभिगमनं तस्य उपदेशानुष्ठानम् अग्नेर एव उपचर्या धर्मशास्त्रानुगमनं तद अर्थावबोधः तेन अवष्टम्बाः तत्र यथोक्ताः क्रियाः सताम् उपासनम् असतां परिवर्जनम् असंगति दुर्जनेन सत्यं सर्वभूत हितम् अपरुषम् अनतिकाले परीक्षं वचनं सर्व प्राणिषु च आत्मनिव अवेक्षा सर्व असमास्मरणम् असंकल्पनम् अप्रार्थनम् अनभिभाषणं च स्त्रीणां सर्व परिग्रहत्यागः कौपीनं प्रच्छादनार्थं धातुराग निवसनं कंथासीवन हेतोः शुचिपिप्पलकं शौचाधान तोर्जलकुंडिका दंडधारणं भेक्षचर्यार्थं पात्रं प्राणधारणार्थं एककालम् अग्राम्यो यथोपपन्नो अभ्यवहारः श्रमापानयनार्थं शीर्णशुष्क पर्ण तृणास्तरुणोपधानां ध्यान हेतोः काय निबंधनं वनेषु एव निकेतवासः तंद्रा निद्रालस्यादि कर्मवर्जनम् इंद्रियार्थेषु अनुरागोत्पताप निग्रहः सुप्त स्थितगत प्रेक्षिताहार विहार प्रत्यंगे चेष्टादिकेषु आरंभेषु स्मृतिपूर्विका प्रवृत्तिः सत्कारस्तु
ती ग्रहावमान क्षमत्वम शुद्ध पिपासाया सम सा श्रम शीत उष्ण वात वर्षा सुख दुःख संस्पर्श सहत्वम शोक दैन्य मान द्वेग मद लोभ राग ईर्षा भय क्रोधादिभि असंचलनम अहंकारादि शुपसर्ग संज्ञा लोकपुरुषयो सर्गादि सामान्यावेक्षणं कार्याकालत्यभयं योगारंभे सततम अनिर्वेदः सत्वोत्साह अपवर्गाय धीधृति स्मृति बलादानं नियमनम इंद्रियाणां चेतसि चेतसा आत्मनि आत्मनश्च धातुभेदेन शरीर अवयव संख्यानाम् अभीक्षणं सर्वं कारणवद् दुःखमस्वम् अनित्यत्वम् अति उपगमः सर्वप्रवृत्तिषु अध्वंसज्ञा सर्वसन्न्यासे सुखम इति अग्निवेशः एष मार्गो अपवर्गाय अतो अन्यथा बध्यते इति उदयनानि व्याख्यातानि भवन्ति चात्र एतैः अविमलं सत्वं शुद्ध्योपायैर्विशुध्यति मृज्यमाण इवादर्शैस्तैलचैलकचादिभिः ग्रह अम्बुदरजो धूम निहार एर समावृतं यथार्कमण्डलं भाति भाति सत्वं तथामलं ज्वलत्यात्मनि संरुद्धं तत्सत्वं संवृतायने शुद्धा स्थिराः प्रसन्नार्चिदीपो दीपाशय यथा शुद्ध सत्वस्य या शुद्धा सत्या बुद्धि प्रवर्तते यया भिन्नत्यतिबलं महामोहमयं तमः सर्वभाव स्वभावज्ञो यया भवति निस्पृहा योगं यया साधयते सांख्यः संपद्यते यया नौपैत्यहंकारं नोपास्ते कारणं यया नालंबते किंचित सर्वं सन्न्यस्यते यया याति ब्रह्म यया नित्यं अजरं शांतम् अव्ययं विद्या सिद्धिर्मतिमेधा प्रज्ञा ज्ञानं च सामता लोके विततम आत्मानं लोकं चात्मनि पश्यतः परावरदृशः शान्तिर्ज्ञानमूलान नश्यति पश्यतः सर्वभावान् हि सर्वावस्थासु सर्वदा ब्रह्मभूतस्य संयोगो न शुद्धस्य उपपद्यते न आत्मनः करणाभावात् लिंगम अपि उपलभ्यते स सर्वकरणायोगात् मुक्त इति अभिधीयते विपापं विरजः शान्तं परमक्षरव्ययम् अमृतं ब्रह्मनिर्वाणं पर्यायि शान्तिरुच्यते एतत् सौम्य विज्ञानं यज्ञात्वा मुक्त संशयः मुनयः प्रशमं जग्मुर्वित मोहरजस्पृहाः तत्र श्लोकौ सप्रयोजनमुद्दिष्टं लोकस्य पुरुषस्य च सामान्यं मूलमुत्पत्तौ निवृत्तौ मार्ग एव च शुद्ध सत्व समाधानं सत्या बुद्धिश्च नैष्ठिकी विचय पुरुषस्य उक्ता निष्ठा च परमर्षुणा इति अग्निवेश कृते तंत्रे चरक प्रति संस्कृते शारीर स्थाने पुरुष विचय शारीरं नाम पंचमोऽध्यायः षष्ठोऽध्यायः अतः शरीर विचयं शारीरं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः शरीर विचयः शरीर उपकारार्थम् इष्यते ज्ञात्वा हि शरीर तत्त्वं शरीर उपकारकरेषु भावेषु ज्ञानमुत्पद्यते तस्मात् शरीर विचयं प्रशंसन्ति कुशलः तत्र शरीरं नाम चेतनाधिष्ठानभूतं पंचमहाभूत विकार समुदायात्मकं समयोगवाही यदा हि अस्मिन् शरीरे धातवो वैषम्यम् आपद्यन्ते तदा क्लेशं विनाशं वा प्राप्नोति वैषम्यं गमनं हि पुनर्धातूनां वृद्धिरासगमनम् अकारस्नेन प्रकृत्या च योगपद्येन तु विरोधिनां धातूनां वृद्धिरासो भवतः यदि यस्य धातोर्वृद्धिकरं तत्तो विपरीतगुणस्य धातोः प्रत्यवायकरं सम्पद्यते तदेव तस्मात् भेषजं सम्यक् अवचार्यमाणं युगपद्न्यूनातिरिक्तानां धातूनां साम्यकरं भवति अधिकम् अपकर्षति न्यूनाम् आप्यायति एतावदेव हि भैषज्यप्रयोगे फलम् इष्टं स्वस्थवृत्तानुष्ठाने च यावत् धातूनां साम्यं स्यात् स्वस्थैः अपि धातूनां साम्यानुग्रहार्थम् एव कुशला रसगुणान् आहार विकारांश पर्यायेन शक्त्योपयोक्तुं सात्म्य समाज्ञातान् एक प्रकार भूयिष्ठांश्च उपयुञ्जानास्तद्विपरीतकस् रस आज्ञातया चेष्टया सममिच्छन्ति कर्तुं देशकाल आत्मगुण विपरीतानां हि कर्माणाम् आहार विकाराणां च क्रियोपयोगः सम्यक् सर्व अतियोगसन्धारणम् असन्धारणम् उदीर्णानां च गतिमतां साहसानां च वर्जनः स्वस्थवृत्तम् एतावद् धातूनां साम्य अनुग्रहार्थम् उपदिश्यते धात्वः पुनः शारीरा समान गुणैः समान गुण भूयिष्ठैः अप्यैः आहार विकारैः अभ्यस्यमानैः वृद्धिं प्राप्नुवन्ति रासं तु विपरीत गुणैः विपरीत गुण भूयिष्ठैर्वा अप्याहारैः अभ्यस्यमानैः तत्र इमे शरीर धातु गुणाः संख्या सामर्थ्यकराः तद् यथा गुरुलघु शीत उष्ण स्निग्ध रुक्षु मंद तीक्ष्ण स्थिर सर मृदु कठिन विशद पिच्छील शक्ष्ण खर सूक्ष्म स्थूल सांद्र द्रवाः तेषु ये गुरुवस्ते गुरुभे आहार विकार गुणैः अभ्यस्यमानैः आप्यायते लघवश्च रासन्ति लघवस्तु लघुभिर आप्यायन्ते गुरुवश्च रसन्ति एवं एव सर्वधातु गुणानां सामान्य योग धृद्धिः विपर्याद्रासः तस्माद् मांसम् आप्यायते मांसेन भूयस्तरम् अन्येभ्यः शरीर धातुभ्यः यथा लोहितं लोहितेन मेदो मेदसा वसा वसया अस्ति तरुणास्तना मज्जा मज्जा मज्जामदना शुक्रं शुक्रेण गर्भस्त्व
आमगर्भेण यत्र यत्र तु एवं लक्षणेन सामान्येन सामान्य अवताम आहार विकाराणां सान्निध्यं सात् सन्निहितानां वाप्ययुक्तत्वात् न उपयोगो वृणीत्वाद अन्यस्मात् वा कारणात् स च धातुरभि वर्धयितव्यः स्यात् तस्य च समान गुणाः स्युः आहार विकारः अस्य व्यास तत्र समान गुण भूयिष्ठानाम् अन्य प्रकृतीनाम् अप्यव आहार विकाराणाम् उपयोगः स्यात् तद्यथा शुक्रक्षये क्षीरसर्पीश उपयोगो मधुर स्निग्ध शीत समाख्यातानां च अपरेषां द्रव्याणां मूत्रक्षये पुनरिक्षुरस वारुणिमण्ड द्रव मधुर अम्ल लवणोपक्लेदीनां पुरुषक्षये कुल्माश माश कुष्कुंडा अज मध्य अवशाक धान्य अम्लानां वातक्षये कटुतिक्त कषाय वृक्ष लघु शीतानां पित्तक्षये अम्ल लवण कटुक क्षार उष्ण तीक्ष्णानां श्लेष्मक्षये स्निग्ध गुरु मधुर सांद्र पिच्छिलानां द्रव्याणां कर्मपि यदस्य धातुर्वृद्धिकरं तत्तत् असेव्यम् एवं अन्येषामपि शरीरधातूनां सामान्य विपर्यायभां वृद्धिरासौ यथा कालं कार्यौ एते सर्वधातूनाम् एकैकशो अतिदेशतश्च वृद्धिरासकराणि व्याख्यातानि भवन्ति। कार्स्नेन शरीर वृद्धि करस्तु में भावा भवन्ति तद्यथा कालयोगः स्वभाव संसिद्धिः आहार सौष्ठवम् अविघातश्च बल वृद्धि करास्तु में भावा भवन्ति तद्यथा बलवत् पुरुषे देशे जन्म बलवत् पुरुषे काले च सुखश्च काल योगः बीज क्षेत्र गुण संपच्च आहार संपच्च शरीर संपच्च सात्म्य संपच्च सत्व संपच्च स्वभाव संसिद्धिश्च यौवनं च कर्म च संहर्षश्च इति आहार परिणाम करास्तु में भावा भवन्ति तद्यथा ऊष्मा वायु क्लेद स्नेह काल समयोगश्च इति तत्र तु खलु येषाम् ऊष्मादीनाम् आहार परिणाम कराणां भावानाम् इमे कर्म विशेषा भवन्ति तद्यथा ऊष्मा पचति वायुर अपकर्षति क्लेदः शैथिल्यम् आपादयति स्नेहो मार्दवं जनयति कालः पर्याप्तिम् अभिनिर्वर्तयति समयोगस्तु येषां परिणाम धातु साम्यकरः सम्पद्यते परिणमस्तु आहारस्य गुणः शरीर गुण भावम् आपद्यन्ते यथा समविरुद्धः विरुद्धाश्च विहन्युर्विहिताश्च विरोधिभिः शरीरं शरीर गुणः पुनर्द्विविधः संग्रहेण मलभूताः प्रसादभूताश्च तत्र मूलभूतास्ते ये शरीरस्य बाधाकराः स्युः तद् यथा शरीरछिद्रेषु उपदेहः पृथक् जन्मानो बहिर्मुखाः परिपक्वाश्च धातवः प्रकुपिताश्च वातपित्तश्लेष्माणाः ये च अन्ये अपि केचित् शरीरे तिष्ठन्तु भावाः शरीरस्य उपघाताय उपपद्यन्ते सर्वास्तात् मले संचक्ष्महे इतरांसु प्रसादे गुरुवादिंश द्रवान्तान् गुणभेदेन रसादिंश शुक्रान्तान् द्रव्यभेदेन तेषां सर्वेषाम् एव वातपित्तश्लेष्माणो दुष्टा दूषयितारो भवन्ति दोष स्वभावात् वातादीनां पुनर्धात्वन्तरे कालान्तरे प्रदुष्टानां विविधा शीतपीति अध्याये विज्ञानायुक्तानि एतावत्येव दुष्ट दोष गतिर्यावत् संस्पर्शनात् शरीर धातूनां प्रकृतिभूतानां तु खलु वातादीनां फलम् आरोग्यं तस्माद् येषां प्रकृतिभावे प्रयतितव्यं बुद्धिम् अद्भिर् इति भवति चात्र शरीरं सर्वथा सर्वं सर्वदा वेदयोभिषक् आयुर्वेदं सकार्त्स्नेन वेदलोक सुखप्रदम् एवं वादिनं भगवन्तम् आत्रेयम् अग्निवेशुवाच श्रुतम् एतद् उक्तं भगवता शरीराधिकारे वचः किन्नु खलु गर्भस्याङ्गं पूर्वमभिनिर्वर्तते कुक्षौ कुतो मुखः कथं च अन्तर्गतस्तिष्ठति किम् आहारश्च वर्तयति कथं भूतश्च निष्क्रामति कैश्र अयम् आहार उपचारैर्जातः सद्यो हन्यते कैर्व्याधिर अभिवर्धते किं चास्य देवादि प्रकोप निमित्ता विकाराः संभवन्ति आहुर्स्विन्न किंचास्य कालाकाल मृत्योर भावाभावयोर भगवान अध्यवस्यति किंचास्य परमायु काणिचस्य परमायुषो निमित्तानि इति तम एवं उक्तवन्तम् अग्निवेशं भगवान् पुनर्वसुर आत्रेय उवाच पूर्व उक्तम् एतद् गर्भावक्रान्तौ यथा अयम् अभिनिर्वर्तते कुक्षौ यच्चस्य यदा संतिष्ठते अंगजातं विप्रतिवादास्तु अत्र बहुविधाः सूत्रकृतां ऋषीणां सन्ति सर्वेषां तानपि निबोधोच्यमानान् शिरः पूर्वम् अभिनिर्वर्तते कुक्षाव इति कुमारशिरा भरद्वाजः पश्यति सर्वेन्द्रियाणां तद् अधिष्ठानम् इति कृत्वा हृदयमिति काङ्कायनो बाह्यभिषक् चेतनाधिष्ठानस्त्वात् नाभिरिति भद्रकाप्यः आहारागम इति कृत्वा पक्वाशय गुदम् इति भद्रशोणाकः मारुताधिष्ठानत्वात् हस्तपादम् इति बडिशः तत्करणत्वात् पुरुषस्य इन्द्रियाणि इति जनको वैदेहाः तानि अस्य बुद्ध्याधिष्ठानानि इति कृत्वा परोक्षत्वात् अचिन्त्यम् इति मारीचिः कश्यपः सर्वांग अभिनिर्वृत्तिर्युगपत् इति धन्वन्तरिः तदुपपन्नं सर्वांगानां तुल्यकालम् अभिनिर्वर्तत्वात् हृदय प्रभृतीनां सर्वांगानां हि अस्य हृदयं मूलम् अधिष्ठानं च केशाचित्
भावानां तच तस्मात् पूर्वाभिनिर्वृत्तिरेषां तस्मात् हृदयप्रभृतीनां सर्वाङ्गानां तुल्यकालाभिनिर्वृत्तिः सर्वे भावा हि अन्योन्य प्रतिबद्धाः तस्मात् यथा भूतदर्शनं साधु। गर्भस्य खलु मातुः पृष्ठाभिमुख ऊर्ध्वशिराः संकुच्य अङ्गन्यास्तेन अन्तकुक्षौ व्यपगत पिपासा बुभुक्षस्तु खलु गर्भः परतन्त्रवृत्तिर्मातरम् आश्रित्य वर्तयत्योपस्नेह उपस्वेदाभ्यां गर्भाशये सदसद्भूताङ्गव्यवः तदनन्तरं हि अस्य कश्चित् क्लोम कूपायन हि उपस्नेहः कश्चित् नाभिनाड्ययनैः नाभ्यां यस्य नाडी प्रसक्ता नाड्यां च अपरा चस्य मातुः प्रसक्ता हृदये मातुहृदयं यस्य तामम् अपराम् अभिसंप्लवते शिराभिः सन्दमानाभिः स तस्य रसो बलवर्णकरः सम्पद्यते स च सर्वरसवान् आहारः स्त्रिया हि अपन्नगर्भाया स्त्रिधा रसः प्रतिपद्यते स्वशरीरपुष्टये स्तन्याय गर्भवृद्धये च स तेन आहारेण उपष्टब्धः परतन्त्रवृत्तिर्मातरमाश्रित्य वर्तयन्त्यर्गतः स च उपस्थितकाले जन्मनि प्रसूतिं मारुतयोगात् परिवृत्त्या वाक्शिरा निष्क्रामयत्यपत्यपथेन एषा प्रकृतिः विकृतिः पुनरतो अन्यथा परन्तु अतः स्वतन्त्रवृत्तिर्भवति तस्य आहार उपचारौ जातिसूत्रे उपदिष्टाव विकारकरौ च अभिवृद्धिकरौ भवतः ताभ्याम् एव च विषमसेविताभ्यां जाताः सद्य उपहन्यते तरुररिवाचिर व्यपरोपिता वातातप अभ्यां प्रतिष्ठितमूलः आप्तोपदेशात् भूतरूपदर्शनात् समुत्थान लिंग चिकित्सित विशेषाच्च दोष प्रकोपानुरूपा देवादि प्रकोपनिमित्ता विकाराः समुपलभ्यन्ते कालाकाल मृत्योस्तु खलु भावाभावयोर् इदमध्यवसितं नः यः कश्चिन् म्रियते स काल एव म्रियते न हि कालात् छिद्रमस्ति इति एके भाषन्ते तच्च असम्यक् न हि अच्छिद्रता स छिद्रता वा कालस्योपपद्यते कालस्वलक्षणस्वभावात् तत्राहुरपरे यो यदा म्रियते स तस्य नियतो मृत्युकालः स सर्वभूतानां सत्यः समक्रियत्वादिति एतदपि च अन्यार्थग्रहणं न हि कश्चिदन्न म्रियत इति समक्रियः कालो हि आयुषः प्रमाणम् अधिकृत्य उच्यते यस्य चेष्टं यो यदा म्रियते स तस्य मृत्युकाल इति तस्य सर्वे भावा यथा स्वनियतकाला भविष्यन्ति तच्च नोपपद्यते प्रत्यक्षं हि अकाल आहार वचनकर्मणां फलमनिष्टं विपर्यय च इष्टं प्रत्यक्षतश्रूपलभ्यते खलु कालाकाले व्यक्तिस्तासु तासु अवस्थासु तम अर्थम अभिसमीक्ष तद्यथा कालो अयमस्य व्याधेः आहारस्य औषधस्य प्रतिकर्मणो विसर्गस्य अकालो वा इति लोके अपि एतद्भवति काले देवो वर्षत्य काले देवो वर्षति काले शीतम अकाले शीतम काले तु अपत्यकाले तपति काले पुष्पफलम अकाले च पुष्पफलमिति तस्मात् उभयम् अस्ति काले मृत्युरकाले च नैक्रान्तिकम् अत्र यदि काले मृत्युर्न स्यात् नियतकाल प्रमाणम् आयुः सर्वं स्यात् एवं गते हिताहितज्ञानम् कारणं स्यात् प्रत्यक्ष अनुमान उपदेशाश्च प्रमाणानि स्युर्ये प्रमाणभूताः सर्वतन्त्रेषु यहि आयुष्यानि अनायुष्यानि च उपलभ्यन्ते वाग्वस्तुमात्रम् एव एतद्वादं ऋषया मन्यन्ते न अकाले मृत्युरस्त इति वर्षशतं खलु आयुषः प्रमाणम् अस्मिन् काले तस्य निमित्तं प्रकृति गुणात्मसम्पत् स आत्म्य उपसेवनं च इति तत्र श्लोकः शरीरं यद्यथा तच्च वर्तते क्लिष्टमामयैः यथा क्लेशं विनाशं च याति ये च अस्य धातवाः वृद्धिरासौ यथा तेषां क्षीणानाम् औषधं च यत् देहवृद्धिकराभावा बलवृद्धिकराश्चर्ये परिणामकराभावा या च तेषां पृथक्क्रिया मलाख्या सम्प्रसादाख्या धातवाः प्रश्न एव च नवको निर्णयश्चास्य विधिवत् सम्प्रकाशितः तथ्या शरीरविचये शारीरे परमर्षिणा इति अग्निवेशकृते तन्त्रे चरकप्रति संस्कृते शारीरस्थाने शरीरविचय शारीरं नाम षष्ठोऽध्यायः सप्तमोऽध्यायः इति अस्माः भगवान् आत्रेयः शरीरसंख्याम् अवयवशः कृत्स्नं शरीरं प्रविभज्य सर्वशरीरसंख्यान प्रमाण ज्ञान हेतोर्भगवन्तम् आत्रेयम् अग्निवेश प्रपच्छ तमुवाच भगवान् आत्रेयः शृणुमन्तुम् अग्निवेश सर्वशरीरम् आचक्षणास्य यथा प्रश्नम् एकमना यथावत् शरीरे षट्त्वचाः तद्यथा उदकधरा त्वग्बाह्या द्वितीया त्वश्रुग्धरा तृतीया सिद्मकिलाससम्भवाधिष्ठाना चतुर्थी दद्रुकुष्ठसम्भवाधिष्ठाना पंचमी तु अलजी विदरति मांस अदरति संभवाधिष्ठाना षष्ठी तु यस्यां
छिन्नायां ताभ्यम अत्यंत इव च तमः प्रविशति यां च अप्यधिष्ठाय अरुंषि जायते पर्वसु कृष्ण रक्तानि स्थूलमूलानि दुश्चिकित्स्यातमानि च इति षट्त्वचः एताः षडङ्गं शरीरम् अवत्य तिष्ठन्ति। तत्र अयं शरीरस्य अङ्गविभागः तद्यथा द्वौ बाहु द्वे सक्तिनि शिरोग्रीवम् अन्तराधिः इति षडङ्गम् अङ्गम्। त्रीणि षष्टिनि शतान्यस्त्रां सह दन्तोलूखल नखेन तद्यथा द्वात्रिंशद्दन्ता द्वात्रिंशद्दन्त उलूखलानि विंशतिर्नखाः षष्टिः पाणिपादाङ्गुल्यस्थिनि विंशतिः पाणिपादशलाकाः चत्वारि पाणिपादशलाकाधिष्ठानानि द्वे पार्ष्ण्योरस्थिनि चत्वारः पादयोर्गुल्फाः द्वौ मणिकौ हस्तयोः चत्वारर्थयोस्तु चत्वार्य अरत्नोरस्थिनि चत्वारि जङ्घयोः द्वे जानुनि द्वे जानुकपालिके द्वाौ उरुनलकौ द्वाौ बाहुनलकौ द्वावंसौ द्वे अंशफलके द्वावौ अक्षकौ एकं जत्रु द्वे तालुके द्वे शोणिफलके एकं भगास्ति पञ्चचत्वारिंशत् पृष्ठगतानि अस्तीनि पञ्चदशग्रीवायां चतुर्दशोरसि द्वयोः पार्श्वयोश्चतुर्विंशतिः परशुकाः तावन्ति स्थालकानि तावन्ति च एव स्थालकार्बुदानि एकं हणु अस्ति द्वे हणुमूलबन्धने एकास्ति नासिका गण्ड कूटललाटं ललाटं द्वौ शङ्खौ चत्वारि शिरकपालानि इति एवं त्रीणि सषष्टिनि शतानि अस्त्रां सह दन्तोलूखल नखेन इति। पंचेन्द्रियाधिष्ठानानि तद्यथा त्वग्जिह्वा नासिका अक्षिणी कर्णौ च पंचबुद्धीन्द्रियाणि तद्यथा स्पर्शनं रसनं घ्राणं दर्शनं श्रोत्रमिति पंचकर्मेन्द्रियाणि तद्यथा हस्तौ पादौ पायुः उपस्थः जिह्वा च इति हृदयं चेतनाधिष्ठानमेकम्। दश प्राणायतानि तद्यथा मूर्धा कंठः हृदयं नाभिः गुदं बस्ति ओजा शुक्रं शोणितं मांसमिति तेषु षट्पूर्वाणि मर्मसंख्यातानि पंचदश कोष्ठांगानि तद्यथा नाभिश्च हृदयं च क्लोम च यकृच्च प्लीहा च वृक्कौ च बस्तिश्च पुरुषाधारश्च आमाशयश्च पक्वाशयश्च उत्तरगुदञ्च अधरगुदञ्च शूद्रान्त्रं च स्थूलान्त्रं च वपावहनं च इति षट्पञ्चाशत् प्रत्यङ्गानि षट्स्वङ्गेषुपनिबद्धानि यानि अपरिसङ्ख्यातानि पूर्वम् अङ्गेषु परिसङ्ख्यायमानेषु तानि अन्यैः पर्यायैः इह प्रकाश्यानि भवन्ति तद्यथा द्वे जङ्घापिण्डिके द्वे उरुपिण्डिके द्वौ स्पिक्चौ द्वौ वृषणौ एकं शेफाः द्वे उखे द्वौ वंशणौ द्वौ कुकुन्दरौ एकं बस्तिशीर्षम् एकम् उदरं द्वौ स्तनौ द्वौ श्लेष्मभुवौ द्वे बाहुपिण्डिके चिबुकम् एकं द्वौ ओष्ठौ द्वे सुक्रण्यौ द्वौ दन्तवेष्टकौ एकं तालु एका गलशुण्डिका द्वे उपजिह्विके एका गोजिह्विका द्वौ गण्डौ द्वे कर्णशुष्कलिके द्वौ कर्णपुत्रकौ द्वे अक्षिकूटे चत्वारि अक्षिवर्तमानि द्वे अक्षिकणिनिके द्वे भ्रुवौ एका वटुः चत्वारि पाणिपादहृदयानि नव महन्ति छिद्राणि सप्त शिरसि द्वे च अधः एतावदृश्यं शक्यमपि निर्देष्टुम् अनिर्देश्यम् अतः परं तर्क्यमेव तद्यथा नवस्नायुशतानि सप्त शिराशतानि द्वे धमनिशते चत्वारि पेशिशतानि सप्तोत्तरं मर्मशतं द्वे सन्धिशते 29 सहस्राणि नव च शतानि षट्पञ्चाशत् शतकानि शिराधमनीनाम् अनुषः प्रविभज्यमानानां मुखाग्रपरिमाणं तावन्ति च एव केशश्मश्रु लोमानि इति एतद् यथावत् संख्यातं त्वक्प्रभृति दृश्यं तर्क्यमतः परम् एतद् उभयम् अपि न विकल्पते प्रकृतिभावात् शरीरस्य यत्तु अञ्जलिसंख्येयं तद् उपेक्षामः तत्परं प्रमाणम् अभिज्ञेयं तच्च वृद्धिरासयोगी तर्क्यमेव तद्यथा 10 उदकस्य अञ्जलयः शरीरे स्वेन अञ्जलिप्रमाणेन यत्तु प्रच्यवमानं पुरुषम् बध्नाति इति अतियोगेन तथा मूत्रं रुधिरमन्यांश शरीरधातून् यत्तु सर्वशरीरचरं बाह्यात्वगभिर्भवति यत्तु त्वगन्तरे व्रणगतं लसिका शब्दं लभते यच्च उष्मणानुबद्धं लोमकूपेभ्यो निष्पतत् स्वेदशब्दमवाप्नोति तद् उदकं 10 अञ्जलिप्रमाणं नवाञ्जलयः पूर्वस्य आहारपरिणामधातोः यं रस इति आचक्षते 8 शोणितस्य 7 पुरुषस्य 6 श्लेष्मणः 5 पित्तस्य 4 मूत्रस्य 3 वसायाः 2 मेधसः 1 मज्जायाः मस्तिष्कस्य अर्धाञ्जलिः शुक्रस्य तावदेव प्रमाणं तावदेव श्लैष्मिकस्य ओजस् इति एतत् शरीरतत्त्वम् उक्तम् तत्र यद् विशेषतः स्थूलं स्थिरं मूर्तिमत् गुरु खर कठिनम अंगम नखास्ति दंत मांस चर्म वचः केश श्मश्रु लोमकंडरादि तत्पार्थिवं गंधो घ्राणंच
यद्द्रव सरम मंद स्निग्ध मृदु पिच्छिलम रस रुधिर वसा कफ पित्त मूत्र स्वेदादि तदाप्यम रसो रसनंच यत् पित्तम उष्मा च यो याच भाहा शरीरे तत् सर्वम अग्नेयम रूपम दर्शनंच यद उच्छ्वास प्रश्वास प्रश्वास उन्मेष निमेष आकुंचन प्रसरण गमन प्रेरण धारणादि तद वायव्यम स्पर्शः स्पर्शनंच यद विवक्तम यद उच्यते महंती च अनुनि श्रोतांसी तद अंतरिक्षम शब्दाः श्रोत्रंच यत् प्रयोक्तृ तत् प्रधानम बुद्धिर्मनश्च इति शरीर अवयव संख्या यथा स्थूल भेदाना अवयवानां निर्दिष्टा। शरीर अवयवास्तु परमाणु भेदेन परिसंख्येया भवन्ति अति बहुत्वाद अति सूक्ष्मात् अति इंद्रियत्वाच्च तेषां संयोग विभागे परमाणूनां कारणं वायुः कर्म स्वभावाच्च तदेतत् शरीरं संख्यातम् अनेक अवयवं दुष्टम् एकत्वेन संगाः पृथक्त्वेन अपवर्गाः तत्र प्रधानम् असक्तं सर्वसत्ता निवृत्तौ निवर्तते इति। तत्र श्लोको शरीर संख्या यो वेद सर्व अवयवशोभिषक तदज्ञान निमित्तेन स मोहेन न युज्यते अमूढो मोहमूलेश्वर न दोषैरभिभूयते निर्दोषो निस्पृहा शांत प्रशाम्यत्य पुनर्भवा इति अग्निवेश कृते तंत्रे चरक प्रति संस्कृते शारीर स्थाने शरीर संख्या शारीरम नाम सप्तमोऽध्यायः। अष्टमोऽध्यायः अथा तो जाति सूत्रियं शारीरं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः स्त्री पुंसयोर अव्यापन्न शुक्र शोणित गर्भाशयोः श्रेयसीं प्रजामित तोस्तदार्थ अभिनिवृत्तिकरं कर्मोपदेक्ष्यामः। अथापि एतौ स्त्रीपुंसौ स्नेह स्वेदाभ्याम उपपाद्य वमन विरेचनाभ्याम संशोध्य क्रमेण प्रकृतिम आपादयेत् संशुद्धौ चास्थापन अनुवासनाभ्याम उपाचरेच्च मधुर औषध संस्कृताभ्याम घृतक्षीराभ्याम पुरुषं स्त्रियं तु तैलमाशाभ्याम ततः पुष्पात् प्रभृति त्रिरात्रमासीत् ब्रह्मचारिण्य अधशायिनी पाणिभ्याम अन्नम जरजर पानात् पुंजाना न च कांचित मृजाम आपद्येत ततश्चतुर्थे अन्नेन आनुसाद्य सशिरस्कं स्नापयित्वा शुक्लानि वासांस्याच्छादयेत् पुरुषं च ततः शुक्लवाससौ स्नग्दिनौ सुमनस्सावन्योन्य अभिकामौ संवस्येयातां स्नानात् प्रभृति युग्मेषु सुपुत्र कामौ अयुग्मेषु दुरितकामौ न च न्युब्जां पार्श्वगतां वा संसेवेत् न्युब्जाया वातो बलवान् स योनिं पीडयति पार्श्वगतया दक्षिणे पार्श्वे श्लेष्मा स च्युतः पीडधाति गर्भाशयं वामे पार्श्वे पित्तं तदस्याः पीडितं विदहति रक्तं शुक्रेण च तस्मात् उत्तान बीजं गृह्णीयात् तथा हि यथा स्थानम् अवतिष्ठन्ते दोषाः पर्याप्ते च एना शीत उदकेन परिषिञ्चेत् तत्रात्यशीता क्षुधिता पिपासिता भीता विमानाः शोकार्ताः क्रुद्धान्यं च पुमान् स्मिच्छन्ति मैथुने च अतिकामा पानगर्भं धत्ते विगुणां वा प्रजां जनयति अतिबालम् अतिवृद्धं दीर्घरोगिणम् अन्येन वा विकारेण उपसृष्टां वर्जयेत् पुरुषे अपि एत एव दोषाः अतः सर्वदोषवर्जितौ स्त्रीपुरुषौ संसृज्येताम् संजात हर्षौ मैथुने च अनुकूलाविष्टगंधं स्वास्तीर्णं सुखं शयनम् उपकल्प्य मनोज्ञं हितम् अशनम् अशित्वा नात्यश्रुतौ दक्षिणपादेन पुमान् आरोहेत वामपादेन स्त्री तत्र मन्त्रं प्रयुञ्जित अहिरसि आयुरसि सर्वतः प्रतिष्ठासि धाता त्वा ददतु विधाता त्वा ददातु ब्रह्मवर्चसा भव इति ब्रह्मा बृहस्पतिर्विष्णुः सोमः सूर्य तथा अश्विनौ भगवत मित्रा वरुणौ वीरं ददतु मेस्तु सुतम् इत्युक्त्वा स वेशयाताम् सा च इदम् एव आशासित बृहन्तम् अवदातं हर्यक्ष्मोजस्विनं शुचिं सत्त्वसम्पन्नं पुत्रम् इच्छेयम् इति शुद्धस्नानात् प्रवृतस्यै मन्थम् अवदात यवाणां मधुसर्पिभ्यां संसृज्य श्वेताया गोः सरूप वत्सायाः पयसा आलोड्य राजते कांसे वा पात्रे काले काले सप्ताहं सततं प्रयच्छेत पानाय प्रातश्च शालीयवान् विकारान् दधि मधुसर्पिभिः पयोभिर्वा संसृज्य भुञ्जीत तथा सायम् औदात शरण शयन आसन पान वसन भूषणा च स्यात् सायं प्रातश्च शश्वच्छ्वेतं महान्तं वृषभम् आजानेयं वा हरिचन्दनाद् अङ्गं पश्येत् सौम्याभिश्चयेनां कथाभिर्मनो अनुकूल अभिरूपासीत् सौम्याकृति वचनोपचार चेष्टांस स्त्री पुरुषा नितरान् अपि च इन्द्रियार्थानावदातान् पश्येत् सहचर्येश्चयेनां प्रियहिताभ्यां सततम् उपचरेयुस्तथा भर्ता न च मिश्री भावम् आपाद्येयातम् इति अनेन विधिना सप्तरात्रं
स्थिवाष्टमे हन्यात् प्लुत्याद्भिः सशिरस्कं सह भरता आहतानि वस्त्राणि आच्छादयद वदातानि अवदाताश्च स्नजाभूषणानि च बिभ्रूयात् तत् ऋत्विक् प्रागुत्तरस्यां दिश्यगारस्य प्राक्प्रवणम् उदकप्रवणं वा प्रदेशम् अभिसमीक्ष्य गोमय उदकाभ्यां स्थनिण्डलम् उपलिप्य प्रोक्ष्य च उदकेन वेदीमस्मिन् स्थापयेत् तां पश्चिमेनाहत वस्त्रसञ्चये श्वेतार्षभे वाप्यचिन् उपविशेत् ब्राह्मण्यप्रयुक्तः राजन्यप्रयुक्तस्तु वैयाद्घ्रे चर्मण्यान्नुहरे वा वैश्यप्रयुक्तस्तु रौरवे वास्ते वा तत्रोपविष्टः पालाशिभिरङ्गुदीभरौद् उदुम्बिरिभिर्माधुकीभिर्वा समिद्भिरग्निम् उपसमाधाय कुशैः परिस्तीर्य परिधिभिश्च परिधाय लाजैः शक्लुभिश्च गन्धवतीभिः सुमनसोभिरुपकिरेत तत्र प्रणयोदपात्रं पवित्रपूतम् उपसंस्कृत्य सर्पिर आज्यार्थं यथोक्त वर्णानां जाणये आदीन् समन्ततः स्थापयेत् ततः पुत्रकामा पश्चिमतो अग्निं दक्षिणतो ब्राह्मणम् उपविश्यान् अवलभेत् सः भर्त्रा यथेष्टं पुत्रम् आशासाना ततस्तस्या आशासानाया ऋत्विक् प्रजापतिम् अभिनिर्दिश्य योनौ तस्याः काम परिपूर्णार्थं काम्यामिष्टिं निर्वर्तयेत् विष्णुर्योनिं कल्पयस्तु इति अन्यर्चा ततश्च एवाज्येन स्थालिपाकम् अभिधार्य तिर्जुयाद्य यथाम्नायं मन्त्रोपमन्त्रितम् उदपानं तस्यै यद्दद्यात् सर्वोदकार्थान् कुरुष्वेव इति ततः समाप्ते कर्मणि पूर्वं दक्षिणपादम् अभिहरन्ति प्रदक्षिणम् अग्निमम् उपरिक्रामेत् सह भर्त्रा ततो ब्राह्मणान् स्वस्ति वाचयित्वाज्यशेषं प्राश्नीयात् पूर्वं पुमान् पश्चात् स्त्री न च उच्छिष्टम् अवशेषयेत् ततस्तौ सह संवेश्याताम् अष्टरात्रं तथा विधपरिच्छेद आवेव च स्यातां तथा इष्टपुत्रं जनयेताम् या तु स्त्री श्यामं लोहिताक्षं व्यूढरोरस्कं महाबाहुं च पुत्रम् आशासित या वा कृष्णम् उदुदीर्घकेशं शुक्लाक्षं शुक्लदन्तं तेजस्विनम् आत्मवन्तम् एष एव अन्योरपि होमविधिः किन्तु परिबर्हो वर्णवर्जं स्यात् पुत्रवर्णानुरूपस्तु यथा क्षीरेव तयोः परिर्बहो अन्यः कार्यः स्यात् शूद्रा तु नमस्कारम् एव कुर्यात् देव अग्नि द्विज गुरु तपस्वी सिद्धेभ्यः याया च यथा विदं पुत्रमाशासित तस्यास्तां पुत्राशिष मणु निशम्य तांस्तांस अंजन पदान् मनसा अनुपरिक्रामयेत् ततो याया येषां जनपदानां मनुष्याम् अनुरूपं पुत्रम् आशासित सा तेषां जनपदानां मनुष्याणाम् आहार विहार उपचार परिच्छदान् अनुविधस्तु इति वाच्या स्यात् इति एतत् सर्वं पुत्राशिषां समृद्धिकरं कर्म व्याख्यातं भवति न खलु केवलम् एतदेव कर्म वर्ण वैशेष्यकरं भवति अपितु तेजो धातुर अपि उदका अंतरिक्ष धातु प्रायो अवधात वर्णकरो भवति पृथ्वी वायु धातुर प्रायः कृष्ण वर्णकरः सम सर्व धातु प्रायः श्याम वर्णकरः सत्व वैशेष्यकराणि पुनस्तेषां तेषां प्राणिनां माता पितृ सत्व अन्य अंतर्वज्ञा श्रुतश्च अभीक्षणं स्वोचितं च कर्म सत्व विशेषाभ्यासश्च इति यथोक्तेन विधिन उपसंस्कृत शरीरयोः स्त्री पुरुषयोर्भिश्री भावम् आपन्नयोः शुक्रं शोणितेन सह संयोगं समेत्याव्यापन्नम् अव्यापन्नेन योनाव अनुपहतायां प्रदुष्टे गर्भाशये गर्भम् अभिनिर्वर्तयति इति एकान्तेन यथा निर्मले वाससि सुपरिकल्पिते रञ्जनं समुदित गुणम् उपनिपातादेव रागम् अभिनिर्वर्तयति तद्वत् यथा वा क्षीरं दध्नाम् अभिश्रुतम् श्रवणाद् विहाय स्वभावम् आपद्यते दधिभावं शुक्रं तद्वत् एवं अभिनिर्वर्तमानस्य गर्भस्य स्त्री पुरुषत्वे हेतुः पूर्वम् उक्तः यथा हि बीजम् अनुपतप्तं स्वां प्रकृतिम् अनुविधीयते व्रीहिर्वा व्रीहित्वं यवो वा यवत्वं तथा स्त्री पुरुषौ अपि यथोक्तं हेतु विभागम् अनुविधीयते तयोः कर्मणा वेदोक्तेन विवर्तनम् उपदिश्यन्ते प्राग् व्यक्तिभावात् प्रयुक्तेन सम्यक् कर्मणां हि देशकाल
पद उपेतानां नियतम इष्टफलत्वं तथेतरेषाम् इतरत्वं तस्माद् अपन्नगर्भां स्त्रियम् अभिसमीक्ष्य प्राग्व्यक्तिभावात् गर्भस्य पुंसवनम् अस्यै हि दद्यात् गोष्ठे जातस्य निगृहोदस्य प्रागुत्तराभ्यां शाखाभ्यां शृङ्गे अनुपहते आदाय द्वाभ्यां धान्यमाशाभ्यां संपद उपेताभ्यां गौरसरिषपाभ्यां वा सह दध्नि प्रक्षिप्य पुष्पेण पिबेत् तथैव अपराञ्जीवक ऋषभक अपामार्ग सहचर कल्कांश युगपद एकैकशो यथेष्टं वा अपि उपसंस्कृत्य पयसा कुड्यकीटकं मत्स्यकं बोधकाञ्जलौ प्रक्षिप्य पुष्पेण पिबेत् तथा कणकामयान् राजताणायसांश्र पुरुषकान् अग्नि वर्णान् अनुप्रमाणान् दध्नि पयस्य उदकाञ्जलौ वा प्रक्षिप्य पिबेद् अनवशेषतः पुष्पेण एव च शालिपिष्टस्य पच्यमानस्य उष्मान् उपाघ्राय तस्यैव च पिष्टस्य उदकसंसृष्टस्य रसं देहल्याम् उपनिधाय दक्षिणे नासापुटे स्वयम् आसिञ्चेत् पिचुना यच्चान्यदपि ब्राह्मणा ब्रूयुराप्ता वा स्त्रियः पुंसवनम् इष्टं तच्च अनुष्ठेयम् इति पुंसवनानि। अत ऊर्ध्वं गर्भस्थापनानि व्याख्यास्यामः। ऐन्द्री ब्राह्मी शतवीर्या सहस्रवीर्या अमोघा अव्यथा शिवा अरिष्टा वाट्यपुष्पी विश्वक्सेन कान्ता चैति चैत्यासाम् औषधीनां शिरसा दक्षिणेन वा पाणिना धारणम् एताभिश्चैव सिद्धस्य पयसा सर्पिषो वा पानम् एताभिश्चैव पुष्ये स्नानं सदा च ताः समा लभेत् तदा सर्वां जीवनीयोक्तानाम् औषधीनां सदा उपयोगस्तैः उपयोगा विधिभिः इति गर्भस्थापनानि व्याख्यातानि भवन्ति। गर्भ उपघातकरस्तु इमे भावा भवन्ति तद्यथा उत्कट विषम कठिन आसन सेविन्या वातमूत्र पुरीश वेग अनुपरुन्धत्या दारुण अनुचित व्यायाम सेविन्या तीक्ष्ण उष्ण अतिमात्र सेविन्याः परमिताशन सेविन्या गर्भो म्रियते अन्तः कुक्ष्य अकाले वा स्रंसते शोषी वा भवति तथा अभिघात प्रपीडनैः श्वभ्र कूप प्रपात देश अवलोकनैः वा भीक्षणं मातुः प्रपत्यकाले गर्भः तथा अतिमात्र संक्षोभैः यानेन अप्रियातिमात्र श्रवणैर्वा प्रतत उत्तानशयिन्याः पुनर्गर्भस्य नाभ्याश्रया नाडी कंठम् अनुवेष्टयति विवृताशयीनां नक्तं चारिणीं च उन्मत्तं जनयति अपस्मारिणं पुनः कलिकलहशिला व्यवायशिला दुर्वपुष्पमर्रिकं स्त्रैणं वा शोकनित्या भीतम् अपचितम् अल्पायुषं वा अभिध्यात्री परोपतापनीयम् ईर्षुः स्त्रैणं वा तेना त्वायास बहुलम् अतिद्रोहिणम् अकर्मशीलं वा अमर्षिणी चण्डम् औपधिकम् असूयकं वा स्वप्ननित्या तन्धनालुम् अबुधम अल्पाग्निं वा मद्यनित्या पिपासालुम् अल्पस्मृतिम् अनवस्थितचित्तत्वं वा गोधा मांसप्राया शार्करीणम् अश्मरीणां शनैर्मेहिनं वा वराह मांसप्राया रक्ताक्षं क्रथनम् अतिपरुषरोमाणां वा मत्स्यमांसनित्या चीरनिमेषं स्तब्धाक्षं वा मधुरनित्या प्रमेहिनं मुखम् अतिस्थूलं वा अम्लनित्या रक्तपित्तिनं त्वगक्षिरोगिणं वा लवणनित्या शीघ्रबलिपलितं खालित्यरोगिणां वा कटुकनित्या दुर्बलम् अल्पशुक्रम् अनपत्यं वा तिक्तनित्या शोषिणम् अबलम् अनुपचितं वा कषायनित्या श्यावमानाहीनम् उदावर्तिनां वा यद्यच्च यस्य व्याधेर्निदानम् उक्तं तद् आसेवमानान्तर्वर्तिनी तद्निमित्तविकार बहुलम् अपत्यं जनयति पितृजास्तु शुक्रदोषा मातुजैः अपचारैः व्याख्याताः इति गर्भोपघातकरा भावा भवत्युक्ताः तस्माद् अहितान् आहारविहारान् प्रजा सम्पदम् इच्छन्ति स्त्रीविशेषेण वर्जयेत् साध्वावचारा च आत्मानम् उपचरेत् हिताभ्याम् आहारविहाराभ्याम् इति व्याधेशास्त्या मृदुमधुर शिशिर सुख सुकुमार प्रायैः औषध आहार उपचारैः उपचरेत् न चस्त्या वमन विरेचन शिरोविरेचनानि प्रयोजयेत् न रक्तम् अवसेचयेत् सर्वकालं च न स्थापनम् अनुवासनं वा कुर्यात् अन्यत्र अत्यैकाद् व्याधेः अष्टमं मासम् उपादाय वमनादिसाध्येषु पुनर्विकारेषु अत्यैकेषु मृदुभिर्वमनादिभिस्तदर्थकारिभिरुपचाराः स्यात् पूर्णमेव तैल
पात्रम असंक्षोभयता अंतर्वर्तनी भवत्योपचर्या सा च ईद अपचारात् द्वयोस्त्रिषु वा मासेषु पुष्पं पश्येत् नास्या गर्भः स्थास्यतीति विद्यात् अजातसारो हि तस्मिन् काले भवति गर्भः सा चैच्छुतुषु प्रभृतिषु मासेषु क्रोधशोक असूया ईर्ष्या भयत्रास व्यवाय व्यायाम संक्षोभ संधारण विषम आषण यनस्थान क्षुत् पिपासाति योगात् कदाहाराद्वा पुष्पं पश्येत् तस्या गर्भः स्थापनीय विधिम् उपदेक्षामः पुष्पदर्शनाद् एवानां ब्रूयात् शयनं तावत् मृदुसुख शिशिरास्तरण संस्तीर्णम् ईषदवन्त शिरस्कं प्रतिपद्यस्तु इति ततो यष्टिमधुकसर्पिभ्यां परमशिशिरवारिणि संस्थिताभ्यां पीचुम् आप्लव्योस्थ समीपे स्थापयेस्तस्याः तथा शतधौतसहस्रधौताभ्यां सर्पिभ्याम् अधोनाभेः सर्वतः प्रदीयात् सर्वतश्च गव्येन चयनां पयसा सुशीतेन मधुक अम्बुना वा न्यग्रोदादि कषायेन वा परिषेचयेद् अधोनाभेः उदकं वा सुशीतम् अवगाहयेत् क्षीरिणां कषायद्रुमाणां च स्व रस परिपीतानि च एलानि ग्राहयेत् न्यग्रोदादि शृङ्गादि सिद्धयोर्वा क्षीरसर्पिषो पीचुं ग्राहयेत् अतश्च यवक्षमात्रं प्राशयेद् वा केवलं क्षीरसर्पिः पद्मोत्पल कुमुदकिञ्चल कांशस्यै समधु शर्करान् लेहार्थं दद्यात् शृङ्गाटक पुष्कर बीज कशेरुकान् भक्षणार्थं गन्धप्रियङ्ग्वा शीतोत्पल शालुक औदुम्बर शलाटु न्यग्रोध शृङ्गाणि वा पाह्येत् येन आमाजेन पयसा चैनं बलातिबला शालिषष्टिक इक्षुमूल काकोली श्रुतेन समधुशर्करं रक्तशालिनाम् ओदनं मृदु सुरभि शीतलं भोजयेत् लामकपिञ्जल कुरंग शंबर शशहरिण येन कालपुच्छकरसेन वा घृतसुसंस्कृतेन सुखशिशिर उपवात देशस्थं भोजयेत् क्रोधशोक आयास व्यवाय व्यायामेभ्यश्चाभिरक्षेत् सौम्य अभिश्चयीनां कथाभिर्मनो अनुकूलाभिरुपासितः तथा अस्या गर्भस्तिष्ठति यस्याः पुनरामान्वयात् पुष्पदर्शनं स्यात् प्रायस्तस्यात् गर्भोपघातकरं भवति विरुद्ध उपक्रमत्वात् तयोः यस्याः पुनरुष्ण तीक्ष्ण उपयोगात् गर्भिण्या महति संजातसारे गर्भे पुष्पदर्शनं स्यात् अन्यो वा योनिस्त्रयवस्थया गर्भो वृद्धिं न प्राप्नोति निःसृतत्वात् स कालम् अवतिष्ठते अतिमात्रं तमुपविष्टकम् इति आचक्षते केचित् उपवास व्रतकर्मपरायाः पुनः कदा आहारायाः स्नेहद्विषण्या वातप्रकोपणोक्तान्य सेवमानाया गर्भो वृद्धिं न प्राप्नोति परिशुष्कत्वात् स चापि कालम् अवतिष्ठते अतिमात्रम् अस्पन्दनश्च भवति तं तु नागोदरम् इति आचक्षते नार्योस्तयोरुभयोरपि चिकित्सितविशेषम् उपदेक्षामः भौतिकजीवनीय बृहणीय मधुर वातहर सिद्धानां सर्पिषां पयसाम् आमगर्भाणां च उपयोगो गर्भवृद्धिकरः तथा संभोजनम् एतरेव एव सिद्धैश्च घृतादिभिः सुभिक्षायाः अभीक्षणं यानवाहन अपमार्जन विजृम्भणैः उपादानम् इति यस्याः पुनर्गर्भः प्रसुप्तो न स्पन्दते तां शेणमत्स्य गवयशिखी ताम्रचूड तित्तिरीणाम् अन्यतमस्य सर्पिष्मतां रसेन माशयूषेण वा प्रभूतसर्पिषा मूलकयूषेण वा रक्तशालिनाम् ओदनं मृदुमधुरशीतलं भोजयेत् तैलाभ्यङ्गेन च अस्य अभीक्ष्णम् उदरबस्ति वंशन उरुकटि पार्श्वपृष्ठ प्रदेशानि ईषद उष्ण उपचरेत् यस्याः पुनरुदावर्त विबन्धः यस्याद् अष्टमे मासे न च अनुवासनसाध्यं मन्येत् ततस्तस्यात् तद्विकार प्रशमनम् उपकल्पयेत् निरुहम् उदावर्तो हि उपेक्षितः सहसा स गर्भां गर्भिणीं गर्भम् अथवा अतिपातयेत् तत्र वीरण शालिषष्टिक कुशकाश इक्षु वालिका वेतस परिव्या धमूलानां भूतिका अनन्ता काश्मर्य परुषक मधुक मृद्विकानां च पयसा अर्धोदकेन उत्गम्य रसं प्रियाल बिभृतकं मज्जतिल कल्क संप्रयुक्तम् ईषत् लवणम् अनत्युष्णं च निरुहं दद्यात् व्यपगत विबन्धां च एनां सुखसलिल परिषिक्ताङ्गी स्थैर्यकरं विदाहिनम् आहारं भुक्तवतीं सायं मधुरक सिद्धेन तैलेन अनुवासयेत् निब्जां तु एनाम् अवस्थानानाम् अनुवासनाभ्याम् उपचरेत्
यस्याः पुनरतिमात्र दोषोपचयाद्वा तीक्ष्ण उष्णातिमात्र सेवनाद्वा वातमूत्र पुरुष वेग विधारणेर्वा विषमाशन शयन स्थान संपीडनाभिर्घातेर्वा क्रोध शोक ईर्ष्या भय त्रासादिर्भिर्वा साहसैर्वा परैः कर्मभिरन्तः कुक्षेर्गर्भो म्रियते तस्याः स्तिमितं स्तब्धम् उदरमाततं शीतम् आश्मान्तरगतम् इव भवत्यस्पन्दनो गर्भः शूलमधि कम उपजायते न चाव्याः प्रादुर्भवन्ति योनिर्न प्रस्रवति अक्षिणी चस्याः स्रस्ते भवतः ताम्यति व्यथते भ्रमते श्वसिति अरति बहुला च भवति न चास्या वेग प्रादुर्भावो यथावद उपलभ्यते इति एवं लक्षणां स्त्रियं मृतगर्भेयम् इति विद्यात् तस्य गर्भशल्यस्य जरायुप्रपातनं कर्म संशणम् इति आहुरेके मन्त्रादिकम अथर्ववेद विहितम् इति एके परिदुष्टकर्मणा शल्यहर्त्रा हरणम् इति एके व्यपगत गर्भशल्यां तु स्त्रियाम् आमगर्भां सुरा सिधु अरिष्ट मधु मदिरा सवानाम् अन्यतमम् अग्रे सामर्थ्यतः पाययेत् गर्भकोष्ठ शुद्ध्यर्थम् अर्ति विस्मरणार्थं प्रहर्षणार्थं च अतः परम संप्रीणनैः बल अनुरक्षिभिर् स्नेहप्रयुक्तैर्यवाग्वादिभिर्वा तत्काल योगिभिर आहारैः उपचरे दोष धातु क्लेद विशोषण मात्रम कालम अतः परम स्नेह पाणै बस्तिभिर आहार विधिभिश्च दीपनीय जीवनीय बृहणीय मधुर वातहर समाख्यतैः उपचरेत् परिपक्व गर्भशल्यायाः पुनर्विमुक्त गर्भशल्यायास्तद अहरेव स्नेह उपचारः स्यात् परमतो निर्विकारम अप्यायमानस्य गर्भस्य मासे मासे कर्मोपदीक्षमः प्रथमे मासी शंकिता च एद गर्भम आपन्ना क्षीरम अनुपस्कृतं मात्रावत् शीतं काले काले पिबेत् सात्म्यम् एव च भोजनं सायं प्रातश्च भुञ्जीत् द्वितीये मासे क्षीरम् एव च मधुर औषधि सिद्धं तृतीये मासे क्षीरं मधु सर्पिभ्याम् उपसंसृज्य चतुर्थे मासे क्षीरनवनीतम अक्षमात्रम अश्नुयात् पंचमे मासे क्षीरसर्पिः षष्ठे मासे क्षीरसर्पिर् मधुर औषध सिद्धं तदेव सप्तमे मासे तत्र गर्भस्य केशा जायमाना मातुर्विदाहं जनयन्ति इति स्त्रियो भाषन्ते तत् न इति भगवान् आत्रेयः किन्तु गर्भोत्पीडनाद्वातपित्तश्लेष्मणा उरः प्राप्य विदाहं जनयन्ति ततः कण्डुरुपजायते कण्डुमूला च किक्विसाभिः आप्तिर्भवति तत्र कोलोदकेन नवनीतस्य मधुरौषधसिद्धस्य पाणितलमात्रं काले कालेस्य पानार्थं दद्यात् चन्दन मृणाल कल्केश्चस्य स्तनोदरणं विमुग्नियात् शिरीषधातकी सर्षप मधुकचूर्णेर्वा कूटजार्जक बीजमुस्त हरिद्रका कल्केर्वा निम्बकोल सुरस मंजिष्ठा कल्केर्वा पृषत हरिण शशरुधिर युतया त्रिफलाया वा करवीरपत्रसिद्धेन तैलेन अभ्यङ्गाः परिशेखाः पुनर्मालती मधुक सिद्धेन अंबसा जातकंडुश्चर कंडूयनम वर्जयत्वक भेदैरुप्य परिहारार्थम असह्यायां तु कंडवान् उन्मर्दनाद उद्घर्षणाभ्यां परिहारः स्यात् मधुरम आहारजातं मातहरम अल्पस्नेहलवणम अल्पोदोक अनुपानं च भुञ्जीत अष्टमे तु मासे क्षीरयवागुं सर्पिष्मतिं काले काले पिबेत् तत् न इति भद्रकाप्यः पैङ्गल्याबाधो ह्यस्या गर्भभागच्छेद इति अस्तु अत्र पैङ्गल्याबाध इत्यः भगवान् पुनर्वसुरात्रेयः न तु एव एतत् न कार्यम् एवं कुर्वती हि अरोगारोग्य बलवर्ण स्वर संहनन संपद उपेतं ज्ञातीनाम् अपि श्रेष्ठम् अपत्यं जनयति नवमे तु खलु एनां मासे मधुर औषधि सिद्धेन तैलेन अनुवासयेत् अतश्च एव अस्यास्तेलात् पीचुं योनौ प्रणयेत् गर्भस्थान मार्ग स्नेहनार्थं यद इदं कर्म प्रथमं मांसं समुपादाय उपदिष्टमानो मासात् तेन गर्भिण्या गर्भसमये गर्भधारिणी कुक्षि कटिपार्श्वपृष्ठ मृदु भवति वातश्चानुलोमः सम्पद्यते मूत्रपुरुषे च प्रकृतिभूते सुखेन मार्गम् अनुपद्येते चर्मनखानि च मार्दवम् उपायन्ति बलवर्णौ च उपचीयते पुत्रं चेष्टं सम्पद उपेतं सुखिनं सुखेन एषा काले प्रजायतीति प्राक्चैवस्या नवमात् मासात् सूतिकागारं कारयेत् अपरुत्या अतिस्थिर शर्करा कपाले देशे प्रशस्त रूप रस गंधायां भूमौ प्राग्द्वारम् उद्द्वारं वा बैलवानां काष्ठानां तेन इंदुकै इंगुदकानां भाल्लातकानां वारणानां
खादीराणां वा यानि च अन्यानि अपि ब्राह्मणाः शंसयुर् अथर्ववेद विदिस्तेषां वसन आलेपनाच्छादनापिधान संपद उपेतं वास्तु विद्यात हृदययोगाग्नि सलिल उदुखल वर्चः स्थान स्नान भूमि महान समृतु सुखंच तत्र सर्पिस्तैल मधुर सैंधव सौवर्चल कालबीड लवण बिडंग कुष्ठ किलिम नागर पिप्पिल पिप्पिली मूल हस्ती पिप्पली मंडूक पर्णे एला लांगली बचाचव्य चित्रक चिरबिल्व हिंगू सर्षप लशुन कतक कतक कणक कतक कण कणिका निपात सी बल्व जभूर्ज कुलत्थ मैरेय सुरासवाः सन्निहिताः स्युः तथा अश्मानौ द्वौ द्वे कुंड मुसले द्वे उदुखले खरवृषवश्व द्वौ च तीक्ष्णौ सूचिपिप्पिलकौ सौवर्णराजतौ शस्त्राणि च तीक्ष्णायसानि द्वौ च बिल्वम् अयौ पर्यङ्गौ तेन्दुगेङ्गुदानि च काष्ठान्यग्निसन्दूषणानि स्त्रियश्च बहुभूयो बहुशः प्रजाताः सौहार्दयुक्ताः सततमनुरक्ताः प्रदक्षिणाचाराः प्रतिपत्तिकुशलाः प्रकृतिवत्सलास्त्यक्तविषादाः क्लेश सहिन्यो अभिमताः ब्राह्मण अश्वात्थर्वैदविदः श्चान्यद् अपि तत्र समर्थं मन्येत यच्चान्यच्च ब्राह्मणा ब्रूयुः स्त्रियश्च वृद्धास्तत्कार्यं तथा प्रवृत्ते नवमे मासे पुण्यानि प्रशस्त नक्षत्रयो गम उपगते प्रशस्ते भगवतीति शशिनि कल्याणे कल्याणे च करणे मैत्रे मुहूर्ते शान्तिं हुत्वा गो ब्राह्मणम् अग्निमोदकं चादौ प्रवेश्य गोभ्यस्तृणोदकं मधुलाजांश प्रदाय ब्राह्मणेभ्यो अक्षतान् सुमनसो नान्दिमुखानि च फलानि इष्टानि दत्वोदकपूर्वम् आसनस्थेभ्यो अभिवाद्य पुनराचम्य स्वस्ति वाचयेत् ततः पुण्याः शब्देन गो ब्राह्मणं समानुवर्तमाना प्रदक्षिणं प्रविशेत् सूतिकागारं तत्रस्था च प्रसवकालं प्रतीक्षेत् तस्यास्तु खलु इमानि लिङ्गानि प्रजनन काल अभिमतो भवन्ति तद्यथा क्लमो गात्राणां ग्लानिरननस्य अक्षणोः शैथिल्यं बन्धनत्वम् इव वक्षसः कुक्षेर अवसंसरणम् अधोगुरुत्वं वंशण अवस्थित कटिकुक्षि पार्श्वपृष्ठनिस्तोदः योनेः प्रस्रवणम् अनन्नाभिलाषश्चैति ततो अनन्तरम् आवीनां प्रादुर्भावः प्रसेकश्च गर्भोदकस्य आविर्प्रादुर्भावे तु भूमौ शयनं विदध्यात् मृद्वास्तरणोपपन्नं तदध्यासीत् सा तां ततः समन्ततः परिवार्य यथोक्तगुणाः स्त्रियः पर्युपासिरत्नाश्वासयन्त्यो वाग्भिर्ग्राहिणीयाभिः सान्त्वनीयाभिश्च सा च एद आदिभिः संक्लिश्यमानान् प्रजायेत् अथेनां ब्रूयात् उत्तिष्ठ मुसलम् अन्यतरं गृह्णीष्व अनेन एतेद् उलुखलं धान्यपूर्णं मुहुर्मुहुर् अभिज्य इह मुहुर्मुहुर् अवजृम्भस्व चङ्क्रमस्व चान्तारान्तरेति एवम् उपदिश्यति एके तत् नैत्याः भगवान् आत्रेयः दारुण व्यायाम वर्जनं हि गर्भिण्याः सततम् उपदिश्यते विशेषतश्च प्रजनन काले प्रचलित सर्वधातु दोषायाः सुकुमार्या नार्या मुसुल व्यायाम समीरितो वायुरन्तरं लब्ध्वा प्राणान् हिंस्यात् दुष्प्रतिकारतमा हि तस्मिन् काले विशेषेण भवति गर्भिणी तस्मात् मुसलग्रहणं परिहार्य मृषयो मन्यन्ते जृम्भणं चङ्क्रमणं च पुनरनुष्ठेयम् इति अथास्ते तद्यात् कुष्ठै एला लांगली किवचा चित्रक चिरबिल्व चव्य चूर्णम् उपघ्नातुं सा तत् मुहुर्मुहुर् उपचिंद्रेत् तथा भुरुजपत्रधूमं शिंशपासारधूमं वा तस्याश्च अंतरा कटिपार्श्वपृष्ठशक्ति देशानि षदुष्णेन तैलेन अभ्यञ्जाणु सुखम् अवमुद्गीयात् अनेन कर्मणा गर्भो वाक प्रतिपद्यते स यदा जानीयात् विमुच्य हृदयम् उदर मस्यास्त्वा विशति बस्ति शिरोऽवगृह्णाति त्वर अन्ये तेन अमाव्याः परिवर्ते अधो गर्भ इति अस्याम् अवस्थायां पर्यङ्मेनाम् आरोप्य प्रवाहयितुम् उपक्रमेत् कर्णे चास्याम् अन्तरम् इमम् अनुकूला स्त्री जपेत् क्षितिर्जलं वियेत्तेजो वायुर्विष्णुः प्रजापतिः स गर्भां त्वां सदा पान्तु वैशल्यं च दिशन्तु ते प्रसूष्व
त्वमवक्लिष्टा शुभानने कार्तिकेय द्युतिं पुत्रं कार्तिकेयाभिरक्षितम् इति। ताश्च एनां यथोक्तगुणाः स्त्रियो अनुशिष्युः अनागतार्वीर्मा प्रवाहिष्टाः या हि अनागतादिवा प्रवाहते व्यर्थम् एव अस्यास्तत्कर्म भवति। प्रजा च अस्य विकृता विकृतिमापन्ना च श्वासकाश शोषप्लिह प्रसक्ता वा भवति। यथा हि शवथु उद्गार वातमूत्र पुरुष वेगान प्रयतमानो अप्यप्राप्त कालात् न लभते कृच्छ्रेण वाप्नोति तथा अनागत कालं गर्भमपि प्रवाहमानं यथा च एषाम् एव श्वैत्वादीनां सन्धारणम् उपघाताय प्रपद्यते तथा प्राप्त कालस्य गर्भस्य प्रवाहनम् इति। सा यथा निर्देशं कुरुष्व इति वक्तव्या स्यात् तथा च कुर्वती शनैः पूर्वं प्रवाहे ततोऽनन्तरं बलवत्तरं तस्यां च प्रवाहमानायां स्त्रियः शब्दं कुर्युः प्रजाता प्रजाता धन्यं धन्यं पुत्रमिति। तथा अस्या हर्षेणाप्यायन्ते प्राणाः। यदा च प्रजाता स्यात् एवं स्यात् तद् एव अनाम अपेक्षेत काचिदस्य अपरा प्रपन्ना न वेत्ति तस्याचित् अपरा न प्रपन्ना स्यात् अथेनाम् अन्यतमा स्त्री दक्षिणेन पाणिना नाभेरुपरिष्टात् उलभिन्नपीड्य सव्येन पाणिना पृष्ठत उपसंगृह्य तां सुनिर्धूतं निर्धुन्यात् अथास्याः पार्ष्ण्या श्रोणीमाकोटयेत् अस्याः स्फीचा वूप संगृह्य सुपीडितं पीडयेत् अथास्या बालवेन्या कंठतालु परिमृश्येत् भूर्जपत्र काचमणि सर्प निर्भोकेश्चास्या योनिं धूपयेत् कुष्ठतालिसकल्कं बलवजयुषे मैरेयसुरामण्डे तीक्ष्णे कौलत्थे वा युषे मण्डूकपर्णी पिप्पली संपाके वा संप्लाव्य पायेदेनां तथा सूक्ष्म एला किलिम कुष्ठ नागर विडंग पिप्पली काल गुरु चव्य चित्रक उपकुंचिका कल्कम खर वृषभस्य वा जीवतो दक्षिणं कर्णम उत्कृत्य वृषदी जर्जरीकृत्य बलवजकाथादीनाम् आम्ल प्लावानाम् अन्यतमे प्रक्षेप्याप्लाव्य मुहूर्तास्थिम् उद्धृत्य तदा प्लावनं पाय्येदेनां शतपुष्पाकुष्ठ मदन हिंगु सिद्धस्य चैनां तैलस्य पीचुं ग्राहयेत् अतश्चैव अनुवासयेत् एतैरेव चाप्लावनैः फलजीमूत इक्ष्वाकु धामार्गव कूटज कृतवेदन हस्तिपिप्पली उपहितैः आस्थापयेत् तदा स्थापनमस्याः सह वातमूत्र पुरुषैर्निर्हरत्य पराम आसक्तां वा योरेवा प्रतिलोमगत्वात् अपरां हि वातमूत्र पुरुषाणि अन्यानि च अन्तर्बहिर्मार्गाणि सज्जन्ति। तस्यास्तु खलु अपरायाः प्रपतनार्थे कर्मणि क्रियमाणे जातमात्रस्यैव कुमारस्य कार्याणि एतानि कर्माणि भवन्ति तद्यथा अश्मनोः सङ्घट्टनं कर्णयोर्मूले शीतोदकेन उष्णोदकेन वा मुखपरिषेकाः तथा स क्लेशविहितान् प्राणान् पुनर्लभेत् कृष्णकपालिका शूर्पेण च एनम् निष्पुणियोरुद्दिष्टः स्याद् यावत् प्राणानां प्रत्यागमनं ततः प्रत्यागत प्राण प्रकृतिभूतम् अभिसमीक्ष्य स्नानोदक ग्रहण अभ्यासम् उत्पादयेत् अथास्य तालुओष्ठकण्ठजिह्वा परमार्जन भारभेताङ्गुल्या सुपरिलिखित नखया सुप्रक्षालितोपधानकारपास पिचुमत्या प्रथमं परमार्जितास्तस्य च अस्य शिरस्तालु कार्पासपीचुना स्नेहगर्भेण प्रतिसंसादयेत् ततोऽस्यान्तरं सेन्धव उपहितेन सर्पिषा कार्यं प्रच्छर्दनं ततः कल्पना नाड्याः अतस्तस्याः कल्पनविधिभिरुपदेक्ष्यामः नाभिर्बन्धनान् प्रभृष्टाष्टाङ्गुलो अभिज्ञानं कृत्वा छेदनावकाशस्य द्वयोरन्तरयोः शनिर्गृहीत्वा तीक्ष्णेन रोकमराजातायसानां छेदनानाम् अन्यतमेनार्धधारणेन छेदयेत् तामग्रे सूत्रेण उपनिबध्य कंठे अस्य शिथिलम् अवसृजेत् तस्य चेत् नाभिः पचेत् तां लोध्र मधुक प्रियंगु सुरदारु हरिद्रा कल्क सिद्धेन तैलेन अभ्यञ्ज्यात् येषामेव तैलौषधानां चूर्णेन अवचूर्णयेत् इति नाडीकल्पन विधिरुक्तः सम्यक् असम्यक् कल्पने हि नाड्या आयाम व्यायाम उत्तुण्डिता पिण्डलिका विनामिका विजृम्भिका बाधेभ्यो भयं तत्र अविदाहिभिर्वातपित्तप्रशमनैः अभ्यंग उत्सादन परिषेकैः सर्पिभिश्चोपक्रमेत् गुरुलाघवम् अभिसमीक्ष्य अतोऽन्तरं जातकर्म कुमारस्य कार्यं तद्यथा मधुसर्पिषि मन्त्रोपमन्त्रिते यथा म्नायं प्रथमं प्राशितुं दद्यात् स्तन्मत ऊर्ध्वम् एतेन एव विधिना दक्षिणं पातुं
पुरस्तात् प्रयच्छेत अथातः शीर्षतः स्थापयेत् उदककुम्भं मन्त्रोपमन्त्रितम् अथास्य रक्षां विदध्यात् खदीर खदीरक अर्कइन्दु पीलु परुषक शाखाभिरस्यां गृहं समन्ततः परिवारयेत् सर्वतश्च सूतिकागारस्य सदशपातसि तण्डुलिकनकणिकाः प्रकीर्येयुः तथा तण्डुल बलिहोमः सततम् उभयकालं क्रियेतानां कर्मणः द्वारे च मुसलं देहलीमणुं तिरश्चिनं न्यस्येत् वचाकुष्ठ क्षोमक हिङ्गुसर्षपातसि लशुनकणिकानां रक्षोग्न समाख्यातानां चौषधीनां पोट्टलिकां बद्धा सूतिकागारस्य उत्तरदेहल्याम् अवसृजेत् तथा सूतिकायां कण्ठे सुपुत्रायाः स्थालयेत् उदककुम्भपर्येङ्केष्वपि तथैव च द्वयोर्द्वारपक्षयोः कनककण्टक इन्धन वाणग्निस्ति इन्दुककाष्ठेन्धनश्चाग्निः सूतिकागारस्याभ्यन्तरतो नित्यं स्यात् स्त्रियश्चैनां यथोक्तगुणाः सुहृदश्चाणुश्च जानु गुर्याद्दशाहं द्वादशं वा अणुपरतप्रदान मङ्गलाशिषिः स्तुतिगीतवादित्रम् अन्नपान विशदम् अनुरक्तप्रहरुष्टजनसम्पूर्णं च तद्वेश्मकार्यं ब्राह्मण अश्वात्थ अथर्ववेदवित् सततम् उभयकालं शान्ति जुह्यात् स्वस्त्ययनार्थं कुमारस्य यथा सूतिकायाः इति एतद् रक्षाविधानम् उक्तम्। सूतिकां तु खलु बुभुक्षितां विदित्वा स्नेहं पायेत् परमत्या शक्त्या सर्पिस्तैलं वसा मज्जानं वा सात्मीभावम् अभिसमीक्ष्य पिप्पलिमूल चव्यचित्रक शृङ्गबेरचूर्णसहितं स्नेहं पीतवत्याश्र सर्पिस्तैलाभ्याम् अभ्यजस्य वेष्टेत् उदरं महता अच्छेन वाससा तथा तस्या न वायुरुदरे विकृतिम् उत्पद्यात् अनवकाशत्वात् जीर्णे तु स्नेहे पिप्पल्यादिभिरेव सिद्धां यवागुं सुस्निग्धां द्रवां मातृशः पायेत् उभकतः कालं चोष्णोदकेन च परिषेचयेत् प्राक् स्नेहयवागुपाणाभ्याम् एवं पञ्चरात्रं सप्तरात्रं वानुपाल्य क्रमेण आप्याययेत् स्वस्थवृत्तम् एतावत् सूतिकायाः तस्यास्तु खलु यो व्याधिरुत्पद्यते स कृच्छ्रसाध्यो भवत्यसाध्यो वा गर्भवृद्धिक्षयित शिथिल सर्वधातुस्त्वात् प्रवाहन वेदन अक्लेदन रक्त निःसृति विशेष शून्य शरीरत्वाच्च तस्मात्तां यथोक्तेन विधिमुपचरेत् भौतिक जीवनीय बृहणीय मधुर वातहर सिद्धैः अभ्यंगो उत्सादन परिचेक अवगाहन अन्नपाणै विधिभिर्विशेषतश्च उपचरेत् विशेषतो हि शून्य शरीराः स्त्रियः प्रजाता भवन्ति। दशमे त्वानि सपुत्रा स्त्री सर्वगन्धे औषधैर्गोरसर्षपलोध्रैश्च स्नाता लघ्वहत शुचिवस्त्रं परिधाय पवित्रेष्ट लघु विचित्रभूषणवती च संस्पृश्य मङ्गलान्युचिताम् अर्चयित्वा च देवतां शिखिराः शुक्लवाससो व्यङ्गाश्च ब्राह्मणान् स्वस्ति वाचयित्वा कुमारम् अहतानां च वाससां सञ्चये प्राक् शिरसम् उदक शिरसं वा संवेश्य देवतापूर्वं द्विजातिभ्यः प्रणमति युक्त्वा कुमारस्य पिता द्वे नामनि कारयेत् नाक्षत्रिकं नामाभिप्रायिकं च तत्र अमिप्रायिकं घोषवदात्यस्थानम् उष्मान्तं वा वृद्धं त्रिपुरुषाणुकम् अनवप्रतिष्ठितं नाक्षात्रिकं तु नक्षत्रदेवता समानाख्यं हि द्वयक्षरं चतुरक्षरं वा वृत्ते च नामकर्मणि कुमारं परीक्षितम् उपक्रमेत् आयुषः प्रमाणज्ञान हेतोः तत्रे मान्य आयुष्मतां कुमाराणां लक्षणानि भवन्ति तद्यथा एकैकजा मृदुः अल्पः स्निग्धाः सुबद्धमूलाः कृष्णाः केशाः प्रशस्यन्ते स्थिरा बहला त्वक् प्रकृत्या अति सम्पन्नम् ईषत् प्रमाणातिवृत्तम् अनुरूपम् पत्रोपमं शिराः व्यूढं दृढं समं सुशिष्ट शंख संधि उरु व्यंजन संपन्नम् उपचितं व्यलिभम् अर्धचंद्राकृति ललाटम् बहलौ विपुल सम पीठौ समौ नीचे वृद्धौ पृष्ठतो अवनतौ सुशिष्ट कर्णपुत्रकौ महाछिद्रौ कर्णौ ईषत् प्रलिम्बी न्यावसंगते समे संहते महत्यो भ्रुवौ समे
समाहित दर्शने व्यक्त भाग विभागे बलवती तेजसोपपन्ने स्वंगापांगे चक्षुषी रुज्वी महोच्छ्वासा वंश संपन्नेश यद अवनताग्रा नासिका महद अजोसुनी विष्टद दंतमास्यम आयाम अविस्तारोपपन्ना श्लक्षणा तन्वी प्रकृति वर्णयुक्ता जिह्वा श्लक्षणम युक्तोपचयमुषोमपन्नम रक्तम तालु महान दीनः स्निग्धो अनुनादि गंभीर समुत्थः धीरः स्वरः नाति स्थूलौ नाति कृशौ विस्तारोपपन्नामास्य प्रच्छादनौ रक्तावोष्टौ महत्यौ हणु वृत्ता नाति महति ग्रीवा व्यूढम उपचितम उरः गूढ़म चतुर्पृष्ठवंशस्त्र विप्रकृष्टान्तरौ स्तनौ अंशपातिनी स्थिरे पार्श्वे वृत्त परिपूर्णयतौ बाहौ शक्तिनी अंगुल्यश्र महद उपचितं पाणिपादं स्थिरा वृत्ताः स्निग्धास्ताम्रास्तुङ्गाः कूर्माकाराः करजः प्रदक्षिणावर्ता स उत्संगा च नाभिः ओरस्त्रिभागहीना समुपचित मांसा कटी वृत्तौ स्थिर उपचित मांसौ नाति उन्नतौ नाति अवनतौ स्फीचौ अनुपूर्वं वृत्त उपचय युक्तावुरौ नाति उपचिते नात्यापचिते एनिपदे प्रगुढशिरा स्थित संधिजंघे नात्योपचितौ नात्यापचितौ गुल्फौ पूर्वापदी अष्टगुणौ पादौ कूर्माकारौ प्रकृतियुक्तानि वातमूत्रपुरुषगृह्णानि तथा स्वप्रजागरण आयासस्मित रुदित स्तनग्रहणानि यच्च किंचिद अन्यदपि अनुक्तम अस्ति तदपि सर्वं प्रकृति संपन्नम इष्टं विपरीतं पुनर् अनिष्टम इति दीर्घायु लक्षणानि अतो धात्री परीक्षाम उपदेक्षामः अथ ब्रूयात् धात्रीमाणय समानवर्णां यौवनास्थां निभृतानाम् अनातुराम अव्यंगम अव्यसनाम अविरूपाम अजुगुप्सिताम देशजातीयाम क्षुद्राम अशूद्रकर्मिणीं कुले जातां वत्सलाम अरोगाम जीवद्वत्सां पुवत्सां पुंवत्सां दोग्धनीम अप्रमत्तान अनुच्चारशायिनी मनन्त्यावसायिनीं कुशल उपचारां शुचिम अशुचि द्वेषिणीं स्तनस्तन्य संपद उपेताम इति तत्र अयं स्तन संपत् नात्योर्ध्वं न अतिलंबवान् अनतिकृशाव अनतिपीनो युक्त पिप्पलकौ सुख प्रपान्नौ च इति स्तन्य संपत्तु प्रकृतिवर्णगंध रसस्पर्शम उदपात्रे च दुह्यमानम् उदकं व्यति प्रकृतिभूतत्वात् तत्र पुष्टिकरम् आरोग्यकरं च इति स्तन्य संपत् अतो अन्यथा व्यापन्नं नेयं तस्य विशेषः शावरुणवर्णं कषायनुरसं विशदम् अनालक्ष्यगन्धं रुक्षं द्रवं फेनिनं लघु अतृप्तिकरं कर्षणं वातविकाराणां कर्तु वातोपसृष्टं क्षीरम् अविज्ञेयं कृष्णनीलपीतताम्र अवभासं तिक्त अम्लकटुकानुरसं कूनप रुधिरगंधि भ्रूशोषणं पित्तविकाराणां कर्तु च पित्तोपसृष्टं क्षीरम् अभिज्ञेयम् अत्यर्थ शुक्लम् अतिमाधुर्योपपन्नं लवणानुरसं घृततैलवसामज्जगन्धि पिच्छिलं तन्तुमद उदकोपात्रे अवसीदत् श्लेष्मविकाराणां कर्तु श्लेष्मोपसृष्टं क्षीरम् अभिज्ञेयम् तेषां तु त्रयाणामपि क्षीरदोषाणां प्रतिविशेषम् अभिसमीक्ष्य यथास्वं यथा दोषं च वमन विरेचन आस्थापन अनुवासनानि विभज्य कृतानि प्रशमनाय भवन्ति पाण अशन विधिस्तु दृष्ट क्षीराया यवगोधूम शाली षष्टिक मुद्ग हरेणुक कुलत्थ सुरा सौवीरक मैरेयक मेदक लशुन करंज प्रायः स्यात् क्षीरदोष विशेषांश अवेक्ष तत्तत् विधानं कार्यं स्यात् पाठामौषध सुरदारु मुस्तमुर्वा गुडुचि वत्सक फल किरात तिक्त कटुक रोहिणी सारी वा कषायाणां च पानं प्रशस्यते तथा अन्येषां तिक्त कषाय कटुक मधुराणां द्रव्याणां प्रयोगः क्षीर विकार विशेषाणाम् अभिसमीक्ष्य मात्रां कालञ्च इति क्षीर विशोधनानि क्षीरजननानि तु मद्यानि सिधुवर्जानि ग्राम्य अणुपदकानि च शाकधान्य मांसानि द्रव मधुर अम्ल लवण भूयिष्ठश्च आहाराः क्षीरण्यश्च औषधयाः क्षीरपानम् अनायासश्च वीरण षष्टिक शाली इक्षुवालिका दर्भ कुशकाश गुंद्र उत्कट मूलकषायाणां च पानमिति क्षीरजननानि धात्री तु यदा स्वादु बहुल शुद्ध दुग्धा स्यात् तदा स्नातानुलिप्ता शुक्लवस्त्रं परिधायेत् इंद्रीं ब्राह्मीं शतवीर्यां सहस्रवीर्याम् अमोघाम् अव्यथां शिवाम् अरिष्टां वाट्यपुष्पीं विश्वक्सेन कान्तां वा बिभ्रत्योषधिं कुमारं प्राङ्मुखं प्रथमं दक्षिणं स्तनं पाययेत् इति धात्रीकर्म अतो अनन्तरं कुमारागार विधिम् अनुव्याख्यास्यामः वास्तु विद्याकुशलः प्रशस्तं रम्यम् अतमस्कं निवातं प्रवातैकदेशं दृढम् अपगत श्वापद
पशु दंष्ट्री मूषिक पतंगम सुविभक्त सलिल उलूखलम मूत्रवर्चः स्थान न भूमिम आहाणम सम मृतु सुखम यथऋतु शयन आसनस्तरण संपन्नम कुर्या तथा सुविहित रक्षा विधान बलि मंगल होम प्रायश्चितम शुचि वृद्ध वैद्यानुरक्त संजन संपूर्णम इति कुमारागार विधि शयन आसन अस्तारण प्रावराणि कुमारस्य मृदु लघु शुचि सुगंधादीनि स्युः स्वेदमल जंतुर्मन्ति मूत्र पुरुषोपसृष्टानि च वर्जानि स्युः असति संभवन्येषां तान्येव च सुप्रक्षालितोपधानानि सुधुपितानि शुद्ध शुष्कान्युपयोगं गच्छेयुः धूपनानि पुनर्वाससां क्षणास्तरण प्रावराणां च यवसर्ष पातसि हिंगु गुग्गुल वचा चोरक वयस्था गोलोमी जटिला पलंकषा अशोक रोहिणी सर्प निर्मोकानि भृतयुक्तानि स्युः मनयश्र धारणीयाः कुमारस्य खंग ऋग्वय वृषभाणां जीवतामेव दक्षिणेभ्यो विषाणेभ्यो अग्रणी गृहीतानि स्युः इन्द्रियाद्याश्च औषधयो जीवकर्षभगौ च यानि चान्यानि अपि ब्राह्मणाः प्रशंस्य अथर्ववेदविदः क्रीडनकानि खलु कुमारस्य विचित्राणि घोषवन्ती अभिरामानि च गुरुणि च अतीक्ष्ण अग्राणि च अनस्य प्रवेशिनी च अपराणहराणि च वित्रासनानि स्युः न हि अस्य वित्रासनं साधु तस्मात् तस्मिन् रुदत्य भुञ्जाने वापि अन्यत्र धीयतामागच्छति राक्षसपि शाच पूतनाद्यानां नामान्यर्जुता कुमारस्य वित्रासनार्थं नामग्रहणं न कार्यस्यात् यदि तु आतुर्यं किंचित कुमारम आगच्छेत् तत् प्रकृति निमित्त पूर्व रूप लिंग उपशय विशेषस्तु अतो अणुबुद्ध सर्व विशेष अनुतय अनातुर औषध देश कालाश्रयण अपेक्षमाणश्चिकित्सितं चिकित्सितुमारेण एतेन मधुर मृदु लघु सुरभि शीत शंकरं कर्म प्रवर्तयन् एवं सात्म्या हि कुमारा भवन्ति तथा ते शर्म लभन्ते चिराय अरोगे तु आरोग वृत्तम आतिष्ठे देशकाल आत्मगुण विपर्ययेन वर्तमानः क्रमेण असात्म्यानि वर्त्योपयुञ्जानः सर्वान्यहितानि वर्जे तथा बलवर्ण शरीरायुषां संपदवम् अवाप्नोति इति एवं एनं कुमारम् अयौवनं प्राप्तेर्धर्मार्थ कौशला गभणाच्च अनुपालयेत् इति पुत्राशिषां समृद्धिकरं कर्म व्याख्यातं तद् आचरण यथोक्तेर्विधिभिः पूजां यथेष्टं लभते अनसूयक इति तत्र श्लोको पुत्राशिषां कर्म समृद्धिकारकं यदुक्तमेतद्महतर्थसंहितं तदाचरन्यो विधिभिर्यथा तथं पूजा यथेष्टं लभते अनसूयकाः शरीरं चिन्त्यते सर्वं दैवामानुषसम्पदा सर्वाभावेर्यस्तस्मात् शरीरं स्थानमुच्यते इति अग्निवेशकृते तंत्रे चरक प्रति संस्कृते शारीरस्थाने जातिसूत्रीयं शारीरं नाम अष्टमोऽध्यायः शारीरस्थानं सम्पूर्णम् आतुरक्षास्तोत्र कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृताः पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्या अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यादिशश्रोते चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिर पान्तु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरवाप्नुहि स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यथा इति स्वाहा एतैर्वेदात्मकैर्मन्त्रीकृत्या व्याधिविनाशनीमयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। धन्यवाद।